अथ श्रीरुद्रकवचम्। ॐ अस्य रुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः, अनुष्टुप् छन्दः, त्र्यम्बकरुद्रो देवता, ह्रां बीजं, श्रीं शक्तिः, ह्रीं कीलकं, मम मानसाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानं। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वासा उवाच। प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्मं प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुर्नासिकायां सदाशिवः वागीशः पातु मे जिह्वामोष्ठौ पात्वमम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहू चैव पिनाकधृक् हृदयं मे महादेव ईश्वरो व्यात् स्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्व उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वं रक्षतु मे सर्वो गात्राणि च यथाक्रमं वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् नित्यं रक्षतु त्रिदशेश्वरः प्रस्थाने सुपदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादथ कालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमापुनीयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने अगमने चैव त्राहि मां भक्तवत्सल। त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा। सर्वज्वरभयं छिन्धि सर्वज्वरभयं छिन्धि सर्वग्रहभयं छिन्धि सर्वग्रहभयं छिन्धि सर्वशत्रून्निवक्त्यापि सर्वव्याधिनिवारणं। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नम इति। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यों नम इति। दुर्वासः प्रोक्तं रुद्रकवचं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। पाशुपतास्त्रस्तोत्रम्। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनासो हि फडन्तं चापदादिनुत्। ॐ नमो भगवते महापाशुपतायातुल बलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय अश्मशानवेतालप्रियाय सर्वविघ्ननिर्कन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय। वेतालवित्रासिने शाकिनी क्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलज्जिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारायस्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैर्ऋताय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अङ्कुशाय फट् गदायै फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्माय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कङ्कालास्त्राय फट् पिच्छिकास्त्राय फट् छुरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पिलिपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्रायै फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यस्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नागास्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौं नरसिंहास्त्राय फट् त्वष्ट्रास्त्राय फट् सर्वास्त्राय फट् खः फट् नः फट् वः फट् पः फट् फः फट् मः फट् श्रीः फट् फेः फट् भूः फट् भुवः फट् स्वः फट् महा फट् जनः फट् तपः फट् सत्यं फट् सर्वलोकफट् सर्वपातालफट् सर्वतत्त्वफट् सर्वप्राणफट् सर्वनाडीफट् सर्वकारणफट् सर्वदेवफट् ह्रीं फट् श्रीं फट् हूं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्याय फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् हुङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् ख्रौं ख्रौं फट् ह्रौं ह्रौं फट् भ्रामय भ्रामय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् सञ्जीवय सञ्जीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट् सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत् शतावर्तेन चोत्पातान् निर्णादौ विजयी भवेत् घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत् पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। आग्नेये पुराणे पाशुपतास्त्रस्तोत्रं सम्पूर्णम्। दारिद्र्यधनशिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविवर्धनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीवसिष्ठविरचितं दारिद्र्यदहन शिवस्तोत्रं सम्पूर्णम्। ॐ अस्य रुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः, अनुष्टुप् छन्दः, त्र्यम्बकरुद्रो देवता, ह्रां बीजं, श्रीं शक्तिः, ह्रीं कीलकं, मम मानसाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्तं पद्मासनस्थं शशिधर्मकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वासा उवाच। प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्मं प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुर्नासिकायां सदाशिवः वागीशः पातु मे जिह्वामोष्ठौ पात्वमम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहू चैव पिनाकधृक् हृदयं मे महादेव ईश्वरो व्यात् स्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्व उमापतिः। बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः। सर्वं रक्षतु मे सर्वो गात्राणि च यथाक्रमं। वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् नित्यं रक्षतु त्रिदशेश्वरः। प्रस्थाने सुपदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां। शीतोष्णादथ कालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं। ममाख्यातं समासेन न भयं तेन विद्यते। प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित्। अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय। त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च। नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने अगमने चैव त्राहि मां भक्तवत्सल। त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणं। कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा। सर्वज्वरभयं छिन्धि सर्वज्वरभयं छिन्धि। सर्वग्रहभयं छिन्धि सर्वग्रहभयं छिन्धि। सर्वशत्रून्निवक्त्यापि सर्वव्याधिनिवारणं। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नम इति। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यों नम इति। दुर्वासः प्रोक्तं रुद्रकवचं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। पाशुपतास्त्रस्तोत्रम्। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनुत्। ॐ नमो भगवते महापाशुपतायातुल बलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय अश्मशानवेतालप्रियाय सर्वविघ्ननिर्कन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलज्जिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हुङ्कारायस्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, नैर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अङ्कुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुद्गराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, छुरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रास्त्राय फट्, शाकिन्यस्त्राय फट्। योगिन्यस्त्राय फट्। दण्डास्त्राय फट्। महादण्डास्त्राय फट्। नागास्त्राय फट्। शिवास्त्राय फट्। ईशानास्त्राय फट्। पुरुषास्त्राय फट्। अघोरास्त्राय फट्। सद्योजातास्त्राय फट्। हृदयास्त्राय फट्। महास्त्राय फट्। गरुडास्त्राय फट्। राक्षसास्त्राय फट्। दानवास्त्राय फट्। क्षौं नरसिंहास्त्राय फट्। त्वष्ट्रास्त्राय फट्। सर्वास्त्राय फट्। खः फट्। नः फट्। वः फट्। पः फट्। फः फट्। मः फट्। श्रीः फट्। फेः फट्। भूः फट्। भुवः फट्। स्वः फट्। मः फट्। जनः फट्। तपः फट्। सत्यं फट्। सर्वलोक फट्। सर्वपाताल फट्। सर्वतत्त्व फट्। सर्वप्राण फट्। सर्वनाडी फट्। सर्वकारण फट्। सर्वदेव फट्। ह्रीं फट्। श्रीं फट्। हूं फट्। स्त्रुं फट्। स्वां फट्। लां फट्। वैराग्याय फट्। मायास्त्राय फट्। कामास्त्राय फट्। क्षेत्रपालास्त्राय फट्। हुङ्कारास्त्राय फट्। भास्करास्त्राय फट्। चन्द्रास्त्राय फट्। विघ्नेश्वरास्त्राय फट्। ख्रौं ख्रौं फट्। ह्रौं ह्रौं फट्। भ्रामय भ्रामय फट्। छादय छादय फट्। उन्मूलय उन्मूलय फट्। त्रासय त्रासय फट्। सञ्जीवय सञ्जीवय फट्। विद्रावय विद्रावय फट्। सर्वदुरितं नाशय नाशय फट्। सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्। शतावर्तेन चोत्पातान् निर्णादौ विजयी भवेत्। घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्। पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। आग्नेये पुराणे पाशुपतास्त्रस्तोत्रं सम्पूर्णम्। दारिद्र्यदहन शिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविवर्धनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीवसिष्ठविरचितं दारिद्र्यदहन शिवस्तोत्रं सम्पूर्णम्। ॐ अस्य रुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः, अनुष्टुप् छन्दः, त्र्यम्बकरुद्रो देवता, ह्रां बीजं, श्रीं शक्तिः, ह्रीं कीलकं, मम मानसाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्तं पद्मासनस्थं शशिधर्मकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वासा उवाच। प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्मं प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुर्नासिकायां सदाशिवः वागीशः पातु मे जिह्वामोष्ठौ पात्वमम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहू चैव पिनाकधृक् हृदयं मे महादेव ईश्वरो व्यात् स्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्व उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वं रक्षतु मे सर्वो गात्राणि च यथाक्रमं वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् नित्यं रक्षतु त्रिदशेश्वरः प्रस्थाने सुपदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादथ कालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमापुनीयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने अगमने चैव त्राहि मां भक्तवत्सल। त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा। सर्वज्वरभयं छिन्धि सर्वज्वरभयं छिन्धि। सर्वग्रहभयं छिन्धि सर्वग्रहभयं छिन्धि। सर्वशत्रून्निवक्त्यापि सर्वव्याधिनिवारणं। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नम इति। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यों नम इति। दुर्वासः प्रोक्तं रुद्रकवचं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। पाशुपतास्त्रस्तोत्रम्। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनासो हि फडन्तं चापदादिनुत्। ॐ नमो भगवते महापाशुपतायातुल बलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय अश्मशानवेतालप्रियाय सर्वविघ्ननिर्कन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलज्जिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हुङ्कारायस्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, नैर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अङ्कुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुद्गराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, छुरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रास्त्राय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, क्षौं नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, महा फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, स्त्रुं फट्, स्वां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हुङ्कारास्त्राय फट्, भास्करास्त्राय फट्, चन्द्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, ख्रौं ख्रौं फट्, ह्रौं ह्रौं फट्, भ्रामय भ्रामय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, सञ्जीवय सञ्जीवय फट्, विद्रावय विद्रावय फट्। सर्वदुरितं नाशय नाशय फट्। सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्। शतावर्तेन चोत्पातान् निर्णादौ विजयी भवेत्। घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्। पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। आग्नेये पुराणे पाशुपतास्त्रस्तोत्रं सम्पूर्णम्। दारिद्र्यदहनशिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविवर्धनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीवसिष्ठविरचितं दारिद्र्यदहनशिवस्तोत्रं सम्पूर्णम्। ॐ अस्य रुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः, अनुष्टुप्छन्दः, त्र्यम्बकरुद्रो देवता, ह्रां बीजं, श्रीं शक्तिः, ह्रीं कीलकं, मम मानसाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानं। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वासा उवाच। प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्मं प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुर्नासिकायां सदाशिवः वागीशः पातु मे जिह्वामोष्ठौ पात्वमम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहू चैव पिनाकधृक् हृदयं मे महादेव ईश्वरो व्यात् स्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्व उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वं रक्षतु मे सर्वो गात्राणि च यथाक्रमं वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् नित्यं रक्षतु त्रिदशेश्वरः प्रस्थाने सुपदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादथ कालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमापुनीयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने अगमने चैव त्राहि मां भक्तवत्सल। त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा। सर्वज्वरभयं छिन्धि सर्वज्वरभयं छिन्धि सर्वग्रहभयं छिन्धि सर्वग्रहभयं छिन्धि सर्वशत्रून्निवक्त्यापि सर्वव्याधिनिवारणं। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नम इति। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यों नम इति। दुर्वासः प्रोक्तं रुद्रकवचं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। पाशुपतास्त्रस्तोत्रम्। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनासो हि फडन्तं चापदादिनुत्। ॐ नमो भगवते महापाशुपतायातुल बलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय अश्मशानवेतालप्रियाय सर्वविघ्ननिर्कन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलज्जिह्वाय सर्वरोगविद्रावणाय। ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हुङ्कारायस्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, नैर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अङ्कुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुद्गराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, छुरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रास्त्राय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, क्षौं नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, मः फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, स्त्रुं फट्, स्वां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हुङ्कारास्त्राय फट्, भास्करास्त्राय फट्, चन्द्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, ख्रौं ख्रौं फट्, ह्रौं ह्रौं फट्, भ्रामय भ्रामय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, सञ्जीवय सञ्जीवय फट्, विद्रावय विद्रावय फट्, सर्वदुरितं नाशय नाशय फट्, सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्, शतावर्तेन चोत्पातान् निर्णादौ विजयी भवेत्, घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। आग्नेये पुराणे पाशुपतास्त्रस्तोत्रं सम्पूर्णम्। दारिद्र्यधनशिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविवर्धनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय। ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीवसिष्ठविरचितं दारिद्र्यदहन शिवस्तोत्रं सम्पूर्णम्। ॐ अस्य रुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः, अनुष्टुप्छन्दः, त्र्यम्बकरुद्रो देवता, ह्रां बीजं, श्रीं शक्तिः, ह्रीं कीलकं, मम मानसाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वासा उवाच। प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्मं प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुर्नासिकायां सदाशिवः वागीशः पातु मे जिह्वामोष्ठौ पात्वमम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहू चैव पिनाकधृक् हृदयं मे महादेव ईश्वरो व्यात् स्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्व उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वं रक्षतु मे सर्वो गात्राणि च यथाक्रमं वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् नित्यं रक्षतु त्रिदशेश्वरः। प्रस्थाने सुपदे चैव वृक्षमूले नदीतटे। सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां। शीतोष्णादथ कालेषु तुहिनद्रुमकण्टके। निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं। ममाख्यातं समासेन न भयं तेन विद्यते। प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित्। अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय। त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च। नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे। गमने अगमने चैव त्राहि मां भक्तवत्सल। त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणं। कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा। सर्वज्वरभयं छिन्धि सर्वज्वरभयं छिन्धि। सर्वग्रहभयं छिन्धि सर्वग्रहभयं छिन्धि। सर्वशत्रून्निवक्त्यापि सर्वव्याधिनिवारणं। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नम इति। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यों नम इति। दुर्वासः प्रोक्तं रुद्रकवचं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। पाशुपतास्त्रस्तोत्रम्। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः। पादतः पूर्वनासो हि फडन्तं चापदादिनुत्। ॐ नमो भगवते महापाशुपतायातुल बलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय अश्मशानवेतालप्रियाय सर्वविघ्ननिर्कन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असङ्ख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीक्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलज्जिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हुङ्कारायस्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैर्ऋताय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदायै फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्माय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कङ्कालास्त्राय फट् पिच्छिकास्त्राय फट् छुरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पिलिपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्रायै फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यस्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नागास्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट्। सद्योजातास्त्राय फट्। हृदयास्त्राय फट्। महास्त्राय फट्। गरुडास्त्राय फट्। राक्षसास्त्राय फट्। दानवास्त्राय फट्। क्षौं नरसिंहास्त्राय फट्। त्वष्ट्रास्त्राय फट्। सर्वास्त्राय फट्। खः फट्। नः फट्। वः फट्। पः फट्। फः फट्। मः फट्। श्रीः फट्। फेः फट्। भूः फट्। भुवः फट्। स्वः फट्। मः फट्। जनः फट्। तपः फट्। सत्यं फट्। सर्वलोक फट्। सर्वपाताल फट्। सर्वतत्त्व फट्। सर्वप्राण फट्। सर्वनाडी फट्। सर्वकारण फट्। सर्वदेव फट्। ह्रीं फट्। श्रीं फट्। हूं फट्। स्त्रुं फट्। स्वां फट्। लां फट्। वैराग्याय फट्। मायास्त्राय फट्। कामास्त्राय फट्। क्षेत्रपालास्त्राय फट्। हुंकारास्त्राय फट्। भास्करास्त्राय फट्। चन्द्रास्त्राय फट्। विघ्नेश्वरास्त्राय फट्। ख्रौं ख्रौं फट्। ह्रौं ह्रौं फट्। भ्रामय भ्रामय फट्। छादय छादय फट्। उन्मूलय उन्मूलय फट्। त्रासय त्रासय फट्। संजीवय संजीवय फट्। विद्रावय विद्रावय फट्। सर्वदुरितं नाशय नाशय फट्। सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्। शतावर्तेन चोत्पातान् निर्णादौ विजयी भवेत्। घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्। पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। आग्नेये पुराणे पाशुपतास्त्रस्तोत्रं सम्पूर्णम्। दारिद्र्यदहन शिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविवर्धनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीवसिष्ठविरचितं दारिद्र्यदहन शिवस्तोत्रं सम्पूर्णम्।